श्रीगणेशाय नमः। अथ श्री महादेवोक्त श्रीविष्णोर्नामस्तोत्रम्। श्रीमहादेव उवाच। विष्णुर्जिष्णुर्विभुर्देवो यज्ञेशो यज्ञपालकः प्रभविष्णुर्ग्रसिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणं कर्मकृत् वामनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् द्युतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदृष्टो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमास्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तिप्रियोऽच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिवर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकेतनः। बद्रीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमोवासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिपुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खे चक्रे गदे शारङ्गे लाङ्गले मुसले हले। किरीटे कुण्डले हारे मेखले कवचे ध्वजे। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुः स्तुतः। सारथे सात्विकः स्वामी सामवेद प्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकेतनः। त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तम। नमो देवाधिदेवाय विष्णवे शाश्वताय च। अनन्तायाप्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतैर्नामभिर्दिव्यः संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वानिदं वचः। विष्णुर्जिष्णुर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णुर्ग्रसिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः। सर्वकारणकारणं कर्मकृत् वामनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् द्युतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदृष्टो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमास्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तिप्रियोऽच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिवर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकेतनः। बद्रीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमोवासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिपुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खे चक्रे गदे शारङ्गे लाङ्गले मुसले हले। किरीटे कुण्डले हारे मेखले कवचे ध्वजे। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुः स्तुतः। सारथे सात्विकः स्वामी सामवेद प्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकेतनः। त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तम। नमो देवाधिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतैर्नामभिर्दिव्यः संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वानिदं वचः। विष्णुर्जिष्णुर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णुर्ग्रसिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणं। कर्मकृत् वामनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् द्युतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदृष्टो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमास्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तिप्रियोऽच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिवर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकेतनः। बद्रीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमोवासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिपुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खे चक्रे गदे शारङ्गे लाङ्गले मुसले हले। किरीटे कुण्डले हारे मेखले कवचे ध्वजे। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुः स्तुतः। सारथे सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकेतनः। त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तम। नमो देवाधिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतैर्नामभिर्दिव्यः संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वानिदं वचः। विष्णुर्जिष्णुर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णुर्ग्रसिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणं। कर्मकृद् वामनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् द्युतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदृष्टो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमास्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तिप्रियोऽच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिवर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकेतनः। बद्रीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमोवासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिपुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खे चक्रे गदे शारङ्गे लाङ्गले मुसले हले। किरीटे कुण्डले हारे मेखले कवचे ध्वजे। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुः स्तुतः। सारथे सात्विकः स्वामी सामवेद प्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकेतनः। त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमा। नमो देवाधिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतैर्नामभिर्दिव्यः संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वानिदं वचः।